గణేష్ నవరాత్రుల సందర్భంగా కొన్ని వెరైటీ వినాయకుడి విగ్రహాలు కనిపించాయి. ఆ వెరైటీ ఏంటంటే ఈ విగ్రహాలు కదులుతాయన్నమాట. ప్రకాశం జిల్లా కనిగిరి పట్టణంలోని బోయపాలెంలో ఈ కదిలే వినాయకుడిని తయారు చేశారు. గణేష్ విగ్రహానికి వెనుక వైపు సుదర్శన చక్రం తిరుగుతూ ఆకట్టుకుంటూ ఉండగా ఆశీస్సులు ఇస్తున్నట్లు వినాయకుడి చేయి కదులుతూ ఉంది. విగ్రహానికి కుడివైపేమో గుండెలను చీలుస్తూ సీతారాముల విగ్రహాలను చూపిస్తాడు హనుమంతుడు. ఈ శ్రీరాముడితో విగ్రహాలతో కూడిన గణేశుడు అందరినీ ఆకర్షిస్తూ ఉన్నాడు. మరి ఈ భారీ గణేశుడి విలువెంతనుకున్నారు? అక్షరాల 4 లక్షల రూపాయలు. 22 అడుగుల భారీ విగ్రహాన్ని ప్రతిష్ఠించారు. ఈ విగ్రహం అందరినీ ఆకట్టుకుంటుంది. अक्षतां समर्पण हरिद्राजून कुंकुमाविलेपन गंधोद्भरं दुरादर्शनं तुष्टां ईश्वरी सर्वभूतानां तामि प्रभवे श्रीगन्धं समर्पण हरिद्राजून कुंकुमाविलेपन समर्पण पुष्पैः पूजयामि सुमुखनाकविलाम्बरं विघ्नविनायकं धूमकेतनं पार्श्वकृतं हेरमस्मन्द्रं महागन्धनकरचर्वादयकं गुरुमुजा गौरवं हेरमवेणलम्बरं निर्गणनं सूरकण्डं पादनासमगयोक्तरक्तनं विघ्नत्रयं सर्वकर्णकनं सर्वाङ्गामजवक्रदण्ड महाकायकोटि सूर्यसमप्रभो निरुद्धिनं कुर्मैदेव सर्वकार्ये सर्वदा गणानां द्वाकरपति कुम्भाङ्गं वस्त्रवस्त्रं ज्येष्ठाजं ब्रह्मणां ब्रह्मस्पदान् श्रुण्वन्नोदिविशेषं महागणपतये नमः। ओं विनायकाय नमः विघ्नराजाय गौरपुत्राय नमः स्कन्धाग्राय नमः दक्षिणाध्यक्षाय नमः शुद्धाय नमः बुद्धिप्रियाय नमः शान्ताय नमः ब्रह्मचारिणाय नमः दैवज्ञाय नमः मुनिसुताय नमः भक्तविघ्नविनाशाय नक्षत्राय नक्षत्राय नमः इन्द्रसिद्धाय मानकराय सर्वसिद्धाय सर्वात्मनाय सुष्ठुरते नमः देवादाय नमः अनेकसिद्धाय सिद्धाय सिद्धास्य समस्तनं बीजपुरफलदाय वरदाय नमः शास्त्रं किरणलम्बरं शुभगणं हरे नमः ब्रह्मनित्याय कालाय नमः ग्रावदिने कामिने नमः सोमसुरावमोचनं बालामोचनं चन्द्रमामरां इंद्राणि रञ्जने कौलसुमं सज्जनमिके इनोदयदायनं दान्तनदामरां श्रीधनाजनं सुदरकुलाभेद्रेण जटलेन कर्कलवासनं चन्द्रमसुसुवडमने सौम्यभक्तं दीर्घनाग्रह समर्पयामि पादं समर्पयामि आज विनवाचनं शुद्ध स्नान समर्पयामि वस्त्रे अक्षतां समर्पयामि अक्षतां समर्पण हरिद्राजून कुंकुमाविलेपन गंधोद्भरं दुरादर्शनं तुष्टां ईश्वरी सर्वभूतानां तामि प्रभवे श्रीगन्धं समर्पण हरिद्राजून कुंकुमाविलेपन समर्पयामि पुष्पैः पूजयामि सुमुखनाकविलाम्बरं विघ्नविनायकं धूमकेतनं पार्श्वकृतं हेरमस्मन्द्रं महागन्धनकरचर्वादयकं गुरुमुजा गौरवं हेरमवेणलम्बरं निर्गणनं सूरकण्डं पादनासमगयोक्तरक्तनं विघ्नत्रयं शुभगणनं सर्वाङ्गामजवक्रदण्ड महाकायकोटि सूर्यसमप्रभो निरुद्धिनं कुर्मैदेव सर्वकार्ये सर्वदा गणानां द्वाकरपति कुम्भाङ्गं वस्त्रवस्त्रं ज्येष्ठाजं ब्रह्मणां ब्रह्मस्पदान् श्रुण्वन्नोदिविशेषं महागणपतये नमः। ओं विनायकाय नमः विघ्नराजाय गौरपुत्राय नमः स्कन्धाग्राय नमः दक्षिणाध्यक्षाय नमः शुद्धाय नमः बुद्धिप्रियाय नमः शान्ताय नमः ब्रह्मचारिणाय नमः दैवज्ञाय नमः मुनिसुताय नमः भक्तविघ्नविनाशाय नक्षत्राय नमः इन्द्रसिद्धाय मानकराय सर्वसिद्धाय सर्वात्मनाय सुष्ठुरते नमः देवादाय नमः अनेकसिद्धाय सिद्धाय सिद्धास्य समस्तनं बीजपुरफलदाय वरदाय नमः शास्त्रं किरणलम्बरं शुभगणं हरे नमः ब्रह्मनित्याय कालाय नमः ग्रावदिने कामिने नमः सोमसुरावमोचनं बालामोचनं चन्द्रमामरां इंद्राणि रञ्जने कौलसुमं सज्जनमिके इनोदयदायनं दान्तनदामरां श्रीधनाजनं सुदरकुलाभेद्रेण जटलेन कर्कलवासनं चन्द्रमसुसुवडमने सौम्यभक्तं दीर्घनाग्रह वैसनं सिद्धिदेकं दुर्वाभ्युपनेन धुन्दमुद्रेण सलेन्द्रमदर्शनं केरळं सलाने सुधाकरेण विधेयनोनागरयेकं सूरकण्डेन सामूसं नामोषं परस्मै नमः सुरतं नमः चिदमय विग्रहण समस्तदेवदाय नमः मायिने नमः मुष्पाय नमः कृष्णाय नमः प्रसन्नात्मने नमः विघ्नेश्वर समस्तोत्रशतनामार्चनं समर्पं धूपमाग्रापयामि दीपं दर्शयामि धूपदीपानन्तरं बलनैवेद्यं